मङ्गलाचरणम्। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं, पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीम्। गतवर्गे अस्माभिः आगमविषये पठितम्। आगमेषु प्रकारत्रयं वर्तते। तत्र टित् इति एकः प्रकारः, कित् इति द्वितीयः, तथा मित् इति तृतीयः प्रकारः आगमस्य। तेषां स्थाननिर्देशविषये सूत्रद्वयम् अथवा परिभाषाद्वयं वयं पठितवन्तः। तेषु टित् आगमः अस्ति चेत् सः कुत्र कर्तव्यः इति प्रश्नश्चेत् आद्यन्तौ टकितौ इति सूत्रेण किम् उच्यते? यदि आगमः टित् अस्ति चेत् आदि यस्य कृते विहितः तस्य आदौ भवेत् इति अर्थः। यदि आदेशः कित् अस्ति चेत् कुत्र कर्तव्यः इति प्रश्नश्चेत् पुनः तेन एव सूत्रेण तया एव परिभाषया उच्यते आद्यन्तौ टकितौ। नाम किं? यदि कित् आगमः अस्ति सः यस्य कृते विहितः तस्य अन्ते भवेत् इति अर्थः। अधुना अवशिष्टः मित् आगमः। मित् आगमः कुत्र कर्तव्यः इति प्रश्नश्चेत् द्वितीयं सूत्रम् अस्माभिः पठितमासीत्, मिदचोन्त्यात् परः। अस्य कः अर्थः? यदि आगमः मित् अस्ति चेत् यस्य कृते विहितः तस्य अन्तिमः यः स्वरः तस्य स्वरस्य अनन्तरं सः मित् आगमः कर्तव्यः। प्रत्येकम् उदाहरणम् अस्माभिः पठितम्। एकम् उदाहरणम् उक्तमासीत्, इडिद्वे इति रूपं यदि साधनीयं चेत् इड् इति धातु वर्तते, ततः द्वे प्रत्ययः परे वर्तते। द्वे प्रत्यये परे सति इडागमः विधीयते। कस्य कृते? इड् धातोः कृते। इट् इति आगमः तस्य टकारस्य इत् संज्ञा वर्तते इति कृत्वा अयम् आगमः टित् अस्ति इति उक्तमासीत्। टित्वात् सः कुत्र कर्तव्यः इति चेत् यस्य कृते विहितः सः आद्यन्तौ टकितौ। नाम किं? यस्य कृते विहितः तस्य आदौ भवेत्। द्वे इति प्रत्यये परे सति इति उक्तमासीत् इति कृत्वा तस्य आदौ यदि क्रियते चेत् इड् इ द्वे, इडि द्वे इति रूपमनेन साध्यते। तथैव मित् आगमस्य कित् आगमस्य उदाहरणम् अस्माभिः पठितम्। अधुना पुनः पुनः तेषाम् आवर्तनं तु भविष्यति, पठिष्यामः। यद्यत् क्रमेण आगच्छति तत्तत् अधुना पश्यामः। सूत्रं दर्शयामि। अद्य अत्र विद्युत् गता। कदाचित् मम अस्य लैपटॉप इत्यस्य बैटरी कदापि समाप्तिं यास्यति। यावत् प्रचलति तावत् पश्यामः। दृश्यते वा? एतत् सर्वम् अस्माभिः पठितं। नोः कुक् टुक् शरी इति सूत्रं पठितमासीत्। अत्र कुक् तथा टुक् इत्यत्र यः ककारः तस्य इत् संज्ञा, कुक् इत्यत्र अन्तिमः ककारः तस्य अपि इत् संज्ञा इति कृत्वा आगमद्वयम् अपि अत्र कित् आगमः आसीत्। सः कुत्र क्रियते इति चेत् यत्र यत्र कित् आगमः सः अन्ते भवति। उदाहरणार्थं प्राङ् अधिक षष्ठ इत्यत्र नोः कुक्टुक्षरि इत्यनेन किम् उच्यते? विकल्पेन भवेत्। कदा? यदि नकारः वर्तते, नकारात्
यदि शर प्रत्याहारस्थ कश्चन वर्णः परे विद्यते चेत् णकारात् तत्र किं भवेत् कुक् आगमः भवेत् अत्र ङ इति वर्णः करेक्ट ततः शर प्रत्याहारस्थ षष्ठः इति वर्णः परे आसीत् इति कृत्वा अत्र किं भवति कुक् आगमः भवति ईदृक् स्थितिः अधुना तथा प्राङ् कुक् इत्यत्र ककार एव अवशिष्यते तो चेत् ककारः उकारः किमर्थं स्थापितम् उकारः तत्र स्थापितः यतोहि उच्चारणार्थः सः वर्तते ककार किमर्थं यतोहि अस्माभिः कित् आगमः आवश्यकः आसीत् इति कृत्वा तत्र ककार अपि स्थापितः अस्तु अधुना स्थिति प्राङ् क प्लस् षष्ठः ककार प्लस् षकारः सः क्षकारे परिवर्तते क प्लस मूर्धन्य शकारे इट बिकम्स क्ष लेटर राइट सो इट विल बिकम प्राङ् षष्ठः इति एकं रूपं तत्र अन्य आचार्याः वदन्ति तत्र चयः द्वितीया शरि इति पौष्करसादेः वचनम् अथवा वाच्यम् इति वक्तव्यम् अस्तु तत्र यत्र यत्र चयः वर्णः वर्तते तत्र तत्र तस्य द्वितीयः कर्तव्यः इति अर्थः द्वितीय नाम वर्गस्य द्वितीय ककारस्य स्थाने खकारः कर्तव्यः चकारस्य स्थाने छकारः कर्तव्यः इत्यादिकं सर्वं ज्ञातव्यम् उदाहरणं प्राङ् षष्ठः अत्र खकारः आदेशः कृतः चेत् इदं रूपं वार्तिककारमतेन भवति कात्यायनमहर्षिणा खकारः उच्यते पाणिनिमतेन प्राङ् षष्ठ इत्यपि रूपं भवति ककारस्य अभावे नाम कित् आगमस्य अभावे प्राङ् षष्ठ इत्यपि रूपं भवति तथैव सुगन् षष्ठः सुगनट् षष्ठः सुगनट् षष्ठः सुगन् षष्ठः इति रूपत्रयम् एतद् ज्ञातम् अधुना अग्रे वयं सरामः धुट् इति कश्चन आगमः वर्तते धुट् अत्र इत् संज्ञा कस्य अस्ति वक्तव्यं टकारस्य इति कृत्वा तस्य किं नाम भविष्यति अधुना सः आगमः कीदृक् यस्य इत् संज्ञा वर्तते तदेव नाम दीयते टकारः इत् यस्य सः टित् आगमः टित् अस्ति अधुना टित् अस्ति इति कृत्वा सः कुत्र भविष्यति यस्य कृते विहितः तस्य एवं सम्यक् ज्ञातव्यं यत्र यत्र टित् आगमः सः यस्य कृते विहितः सः आदौ कित् अस्ति चेत् अन्ते मित् अस्ति चेत् यस्य कृते विहितः तस्य अन्तिमस्य स्वरस्य अनन्तरम् अन्त्यात् स्वरात् परः इति ओके अत्र तु आदौ भवति पश्यन्तु अधुना सूत्रार्थः सूत्रार्थं च ढस्सि ढूट् आगतः विद्युत् आगतः ढस्सि धूट् इति अर्थः कः दात् परस्य सस्य धुड् अत्र सन्धिकार्यं कृत्वा तत्र जष्ट्वं कृतं वस्तुतः धुट् वा इति डकारात् परं यदि सकारः विद्यते तदा तस्य किं भवति धुट् आगमः भवति अधुना पश्यन्तु वस्तुतः डः इति सूत्रे पंचम्यन्तं षष्ठ्यन्तम् उभयतः स्वीकर्तुं शक्यते डात् इति वार्तिककाराः तस्य भाष्यं कुर्वन्ति तथा सि इति षष्ठ्यन्त वस्तुतः सप्तम्यन्तं पदं सि इति किन्तु सूत्रार्थे तस्य पंचमी षष्ठी विभक्ति कृता वर्तते चेत् अयं प्रकारः कथं ज्ञातव्यं वस्तुतः
तत्रापि परम्परा एव कारणं। यदि ते किमपि अर्थं कुर्वन्ति चेत् तस्य किमपि प्रयोजनं वर्तते। अत्र किं तत्र एका पङ्क्ति तत्र पठ्यते भाष्यग्रन्थेषु अथवा परिभाषायाम्। एकनिमिषम्, अत्र किं करणीयं, पञ्चमी खलु। अस्तु। जातम्। अस्तु, अधुना आगच्छति। डः इति पदस्य पञ्चमी विभक्त्यन्तरूपं, सि इत्यस्य सप्तमी विभक्त्यन्तं रूपं, धुट् इति प्रथमान्तं रूपम्। अधुना पदान्ते यदि डकारः वर्तते, पदान्त डकारः यदि अस्ति, ततः अनन्तरं सि, वस्तुतः अत्र सि इति उक्तं सप्तम्यन्तं, तत् सप्तमी विभक्ति षष्ठी विभक्तिषु परिणमते। यदा तस्मात् प्राक् यदि पञ्चमी निर्देशः वर्तते, उभयनिर्देशे पञ्चमी निर्देशः बलीयान् इति तत्र परिभाषा वर्तते। यदि पञ्चमी सूत्रे वर्तते चेत् यद्यपि सूत्रे सप्तम्यन्तं किमपि पदम् आयाति, तस्य अर्थकरणवेलायां षष्ठी विभक्ति करणीया इति वक्तुं शक्यते। अस्तु, अर्थः अवगन्तव्यः तावदेव। कथम् आगच्छति तस्य विषये चिन्तनं मास्तु अधुना। डात् परस्य, डकारात् परस्य यदि सकारः वर्तते, डकारात् परं सकारः यदि अस्ति चेत् धुट् आगमः भवति। किन्तु अयं धुट् आगमः कुत्र करणीयः इति प्रश्नः। अधुना अत्र कस्य कृते विहितः वर्तते? डः। यत्र पञ्चमी अथवा षष्ठी भवति तत् स्थानी भवति। अत्र षष्ठी इति स्वीकृत्य स्थानी इति वक्तुं शक्यते। चेत् षट् एतत् स्थानी, तत्र आगमः विहितः। षट् इत्यस्य पूर्वं कर्तव्यम् उत अनन्तरं कर्तव्यम्? न, डात् इति पञ्चमी विभक्ति इति कृत्वा तत्तु निमित्तं, पूर्वनिमित्तं वर्तते। विहितः कस्य कृते? सन्तः, सस्य धुट् वा स्यात्, सकारस्य धुट् आगमः कर्तव्यः इति ज्ञातव्यम्। किञ्चित् विपरीतम् उक्तमासीत् मया, क्षम्यताम्। सकारस्य कृते विहितः अस्ति धुट् आगमः। अधुना पश्यन्तु, षट् प्लस् धकारः प्लस् सकारः इति स्थितिः सन्तः इत्यस्य। ततः अनन्तरं किं किं भवितुम् अर्हति धकारस्य? स्मर्यते वा अथवा ज्ञायते वा? अधुना षट् प्लस् धकारः प्लस् सन्तः इति स्थितिः। ततः अनन्तरं धकारस्य किं किं भवितुम् अर्हति? धकारात् परं किम् अस्ति? सकारः अस्ति इति कृत्वा धकारस्य परिवर्तनं भविष्यति। कोऽपि आदेशः तत्र भवति। अस्माभिः पठितं सूत्रं, जष्ट्वसन्धि, चर्त्वसन्धि, किमपि भवति वा? यदि हार्ड कॉन्सोनेंट्स परे विद्यन्ते तदा किं भवति? पूर्ववर्णस्य चर्त्व भवति। चर्त्व। खरी झलां, हाँ, खरीच इति सूत्रं, खरी झलां चरस्युः। झल्, अयं धकारः झल् मध्ये आगच्छति। ततः परं यः सकारः सः कठोरवर्णः वर्तते, हार्ड कॉन्सोनेंट वर्तते इति कृत्वा धकारः परिवर्तते। तस्य किं भवति? तकारः भवति। षट् त प्लस् सन्तः। ततः अनन्तरं वस्तुतः अस्य किं कृतमासीत्? जष्ट्वं तु सर्वदा एव भवति। पदान्ते यत्र कुत्रापि
टकार इत्यादिकं भवति तस्य जष्ट्वं करणीयं चेत् तत्र जष्ट्वमपि कृतम् इति चिन्तयामः। षट् प्लस् त प्लस् सन्तः पुनः तस्य डकारस्य टकारः विहितः षट् प्लस् त प्लस् सन्तः अन्तिमं रूपं भवति षट् सन्तः षट् सन्तः इति। अवगतम् इदम्? अत्र कुत्रापि किमपि समस्या अस्ति चेत् पृच्छन्तु, नो चेत् अग्रे सरामः। अस्तु, तत्र एका परिभाषा मया पठिता खलु, उभयनिर्देशे पञ्चमे निर्देशः बलीयान्। अनया परिभाषा किम् उच्यते? पञ्चमी निर्देशस्य बलवत्वात्, पञ्चमी निर्देश बलवती वर्तते इति कृत्वा सप्तम्यन्तं यत् किमपि पदं वर्तते यथा सि, तत् पदमपि षष्ठन्त्यतया परिणमते। अत्र यः सि वर्तते सः सप्तमी विभक्तौ आसीत्, किन्तु पूर्वं पञ्चमी विभक्ति वर्तते इति कृत्वा तस्य सप्तमी विभक्तिपदस्य षष्ठ्यन्तं रूपं भवति अथवा करणीयम् इति अर्थः। अस्तु, तद् नावश्यकः तावत्, किन्तु यदि प्रश्नः सन्ति, यदि प्रश्नः अस्ति यत् अरे सूत्रे तु सि इति सप्तम्यन्तं, सूत्रार्थकरणवेलायां भवद्भिः षष्ठ्यन्तपदं कुतः आनीतम् अथवा किमर्थं कृतं, तस्य कृते इयं परिभाषा साहाय्यम् आचरति। अस्तु, अग्रिमं सूत्रं सरलं वर्तते। नश्च गतसूत्रात् अनुवृत्तिः आगच्छति। अर्थः कः? नान्तात् परस्य सस्य धुट् वा स्यात्। अधुना किं स्यात्? पदान्तनकारः स्यात्। नकारात् परं यदि सकारः विद्यते चेत् तत्र दुट् आगमः क्रियते। अस्तु, उदाहरणं किम् उच्यते? सन् सन्तौ सन्तः एवं रूपं चलति। सन् सन्तौ सन्तः, सन्तं सन्तौ सतः सता सद्भ्यां सद्भिः इत्यादिकं। सन् इति प्रथमान्तं रूपं, प्रथमा विभक्ति एकवचनं, ततः परं सः इति रूपम् अस्ति। सः सन् इति। अस्तु, ततः सन् इति शब्दः यदि पदान्त वर्तते, नकारात् परं यदि सकारः विद्यते, तस्य सकारस्य कृते धुट् आगमः विधीयते। सः कुत्र करणीयः? टित् आगमः अस्ति इति कृत्वा आद्यन्तौ टकितौ नाम आदौ कर्तव्यः, यस्य कृते विहितः। सकारस्य कृते विहितः अस्ति इति कृत्वा सः आदौ स्थापितः। आदौ स्थापितः। अधुना तत्र ध इति अवस्थितिः, तदनन्तरं किं सूत्रं? धकारस्य पुनः तकारः। चर्त्वसन्धि। सन्त् सः इति चर्त्वं कृत्वा पुनः अन्तिमं रूपं भवति सन्त्सः। अयमपि धुट् आगमः उच्यते। कथमस्ति सः? विकल्पेन। यदि धुट् आगमः भवति चेत् इमं रूपं भवति। यदि धुट् आगमः न कर्तव्यः, अभावपक्षे संसः इति रूपम्। एतदपि सरलमेव वस्तुतः। But this is optional, right? This is also optional. Previous, that was also optional. Here also you can write. I haven't right. Let me write down. इति अपरं रूपम्। Okay,
सो डहसि ढुट् ततः नश्च इति सूत्रद्वयम् अस्माभिः पठितम्। अधुना अग्रिमं प्रति गच्छामः। अग्रिमं सूत्रमस्ति शी तुक्। एतावता अस्माभिः धुट् नाम टित् आगमः पठितः। धुट् एकदा एकस्मिन् सूत्रे कुक् टुक् तत्र कित् आगमः दृष्टः आसीत्। अधुना पुनः कित् आगमविषये पठ्यते। सूत्रमस्ति शीतुक्। शीतुक् इत्यस्य कः अर्थः भविष्यति अधुना? चिन्तयन्तु। शी इति का विभक्ति, तुक् इति का विभक्ति? सरलं वर्तते। शी इति पदं षष्ठी न, षष्ठी कथं भवितुमर्हति? अचि इत्यादिकं ज्ञायते खलु। सप्तमी सप्तमी करेक्ट, सप्तमी। तुक् इति प्रथमा probably because it's an agama. प्रथमा एव। शी इति सप्तम्यन्तं, तुक् इति प्रथमान्तं। नाम किम्? अस्य कः अर्थः भवितुम् अर्हति? नकारात् इति अनुवर्तते। नकारात् इति पदम् अनुवर्तते गतसूत्रेण। चेत् अधुना सूत्रार्थं पश्यन्तु। पदान्तस्य नस्य शेपरे तुक् वा, अस्य कः अर्थः? भवन्तः अधुना अर्थं कर्तुं शक्नुयुः। पदान्तस्य नश्ये, पदान्तस्य यः पदान्तनकारः तस्य किं स्यात्? तुक् वा स्यात्। किन्तु कदा? शीपरे सति। शकार हाँ, कालगु शकारे शकारे। परे सति नस्य, कीदृशस्य नस्य? नकार पदान्तस्य नस्य किं भवति? तुक् आगमः भवति इति अर्थः। अधुना पश्यन्तु, तत्र पदस्य पूर्वत्रासिद्धं संहितायाम् इत्यादिकं सर्वं अस्ति एव। अधिकारः तेषां वर्तते। हेमपरे वा, मया यानि सूत्राणि दत्तानि आसन् तेषां पारायणं कुर्वन्तु। हेमपरे वा इति पदम् अस्मात् सूत्रात् अनुवर्तते। अत्र तुक् वा इति पदं स्वीकृतम्। अस्तु, अष्टाध्यायीक्रमेण। ततः मध्ये कानिचन सूत्राणि तु सन्ति एव, किन्तु तेषां साक्षात् उपयोगः नास्ति। किन्तु नश्च इति सूत्रम् अस्माभिः पठितम्, अधुनैव पठितम्। नश्च इत्यन्तात् सूत्रात् किम् अनुवर्तते? पदान्तस्य नस्य इति पदम् अनुवर्तते। अस्मिन् सूत्रे किम् उक्तं? केवलं शीतुक्। तुक् आगमः स्यात् कदा? शेपरे सति, तावदेव। अस्मात् सूत्रात्, शीतुक् इत्यस्मात् सूत्रात् शेपरे तुक् एवमेव वर्तते। किन्तु भवद्भिः अन्यानि पदानि पदान्तात् नस्य वा इति कुतः आनीतं चेत् अस्माभिः संज्ञाप्रकरणे एका पङ्क्ति पठिता आसीत्। सूत्रेषु अदृष्टपदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। स्मर्यते खलु? हलन्त्यम् उपदेशे हलन्त्यम् इति स्यात्। उपदेशः आद्योच्चारणं। ततः अनन्तरं सूत्रेषु अदृष्टपदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। सूत्रेषु यदि अदृष्टपदं वर्तते, सूत्रे तु केवलं शी तुक् इति पदद्वयमेव अस्ति चेत् अन्यानि पदानि कुतः आनीतानि इति प्रश्नश्चेत् सूत्रान्तरात् अनुवर्तनीयम्। अन्येषु अथवा अन्येभ्यः सूत्रेभ्यः वा तथा नश्च इति पदानि अनुवर्तनीयानि इति कृत्वा सूत्रार्थः लभ्यते पदान्तस्य नस्य शेपरे तुक् वा। अस्तु, अधुना साधयन्तु। सन् प्लस् शम्भुः, सन् प्लस् शम्भुः
इति तत्र उक्तम्। उदाहरणं वर्तते। पदान्तनकारः वर्तते, सन् अस्ति, तस्मात् परः शकारः अस्ति, सः अपि लब्धः। अधुना कस्य कृते अयम् आगमः विधीयते? तत् प्रथमं ज्ञातव्यम्। नस्य, पदान्तस्य नस्य स्थानिपदं किं? नकारः। यत्र यत्र स्थानी भवति तत्र तत्र आदेशः अथवा आगमः अथवा प्रत्ययादिकं भवति। अधुना अयम् आगमः षष्ठ्यन्तपदं यत् नकारः तस्य स्थाने भवति, किन्तु अयम् आगमः कीदृग् वर्तते? नाम टित् अस्ति, कित् अस्ति, उत मित् अस्ति इति स्मर्तव्यम्। तुक् इत्यत्र इत्संज्ञा कस्य? अन्ते कस्य? अन्ते कित् न न, कित् हाँ, अन्ते अन्ते भवति, किन्तु अस्मिन् सूत्रे तुक् इत्यत्र कस्य वर्णस्य इत्संज्ञा अस्ति? ककारस्य ककारस्य अस्ति। कित् ककारस्य इत्संज्ञा अस्ति इति कृत्वा सः कित् इति नाम्ना ज्ञायते। इति कृत्वा सः कुत्र कर्तव्यः? तस्य अधुना अन्ते अन्ते भवति। अद्यन्तौ टकितौ कितौ नाम कित् यदि अस्ति चेत् सः अन्ते भवेत्। कस्य अन्ते? यस्य कृते विहितः तस्य अन्ते। अधुना नकारस्य कृते विहितः, नकारस्य अन्ते भवति इति अर्थः। अस्तु चेत् सन् प्लस् त प्लस् शम्भु इति स्थितिः। तुक् इत्यत्र केवलं त अवशिष्यते। अस्तु, तेन किं? सन् प्लस् त प्लस् शम्भु इति स्थितिः वर्तते। अधुना पुनः तत्र तकारस्य शकारस्य यदि संयोगः भवति चेत् तत्र श्चुत्वं भवति। नाम किं? सकार तस्य सूत्रस्य कः अर्थः आसीत्? सकार तवर्गयोः शकार च वर्गाभ्यां योगे शकार च वर्गौ स्तः इति सूत्रम् अथवा सूत्रार्थः आसीत्। अधुना अत्र सकारः अपि अस्ति, नाम तकारः अस्ति, सकारतवर्ग इत्यनयोः तकारः लब्धः। ततः अनन्तरं शकार च वर्गाभ्यां योगे च वर्ग तु नास्ति, किन्तु शकारः लब्धः, तेषां परस्परसंयोगः वर्तते। इति कृत्वा तत्र सकारतवर्गयोः स्थाने शकार च वर्गः भवति इति अर्थः। तवर्गस्य स्थाने च वर्गः भवति। प्रथमः तकारः आसीत्, अत्रापि चकारः कर्तव्यः। अधुना चकारः आगतः। अधुना पुनः तस्मात् प्राक् विद्यमान यः तकारः, तस्य तकारस्य पुनः चकारस्य किं वर्तते? संयोगः वर्तते। पुनः किं भविष्यति? पुनः श्चुत्वं भविष्यति। पश्यन्तु, अत्र किञ्चित् अवगच्छन्तु। विकल्पेन अत्र तुगागमः खलु। विकल्पेन भवति चेत् तत्र किम् अवशिष्यते? नकार। एकनिमेषः, एवं किमर्थं लिखितं मया? सन्त अत्र किञ्चित् परिवर्तनम् आवश्यकम्। अत्र तकारः न भविष्यति, तस्य चकारः जातः। अधुना पश्यन्तु अग्रिमम्। तत्र अधुना चकारः वर्तते, चकारात् प्राक् नकारः अस्ति, अस्य नकारस्य अपि श्चुत्वं भवति इति अर्थः। तेन अत्र साई चकारः शम्भुः इति रूपं जातं। तदनन्तरमपि चकारात् परं शकारः विद्यते,
सूत्रमस्ति षष्ठोटी। तस्य अर्थः भवन्तः स्मरन्ति एव। यदि शकारः चकारात् परं शकारः लभ्यते चेत् तस्य किं भवति, छकारः भवति। तेन सै छम्भुः चकारः अभूत्। अत्रापि कलर् मध्ये करोमि। एतावता सै छम्भुः इति रूपं जातं। पुनः अस्य यः चकारः विद्यते तस्य लोपः भवति झरोझरि सवर्णे। इत्यादीनि सर्वाणि अपि सूत्राणि अस्माभिः पठितानि। तेन चत्वारि रूपाणि अस्माभिः लभ्यन्ते। कथं? यदा झरोझरि सवर्णे इति रूपम् अन्तिमं रूपं क्रियते चेत् तत्र अवशिष्टं रूपं भवति सै छम्भुः इति। अयं लोपः न क्रियते चेत् अन्तिमं रूपं भवति, द्वितीयं रूपं भवति संयच्छम्भुः छकारादेशः कृत्वा। अस्तु, पुनः सै अत्र अयमपि यदा छत्वं न क्रियते तदा इदं रूपं भवति। यदि तुक् आगमः एव विकल्पेन भवति इति कृत्वा यदि तुगागमः नास्ति चेत् तदा सै शम्भुः इति चतुर्थं रूपं लभ्यते। सै शम्भुः। अधुना अस्य कृते किञ्चित् अन्यदपि स्थापयामि, तेन स्पष्टं भविष्यति। पश्यन्तु। सन् प्लस शम्भु इति स्थितिः आसीत्। अयं तुगागमः एव विकल्पेन भवति। तुगागमः विकल्पेन भवति नाम किं? तस्य अभावपक्षे इदं प्रथमं रूपं भवति सै शम्भुः। तत्र केवलं नकारस्य च्युत्वं भवति तावदेव। अस्तु, तत्तु अधुना त्यजन्तु, अग्रे सरन्तु। अग्रे किं किं भविष्यति? सन् प्लस शम्भुः इति स्थितिः आसीत्। तत्र तुगागमः क्रियते। तुगागमः क्रियते चेत् तत्र तकार अवशिष्यते। तकार प्लस शकारतयोः तकारस्य स्थाने स्तोश्चुनाश्चु इत्यनेन श्चुत्वं कृतं। श्चुत्वानन्तरं पुनः चकारः लब्धः। चकारात् पूर्वं यः नकारः तस्य ञकारः कृतः। सै च शम्भुः इति स्थितिः। अधुना एकं रूपं जातं सै शम्भुः। अनेन ततः विद्यमानः यः छकारः तस्य अपि किं भवति? छत्वं भवति षष्ठोटि इति सूत्रेण। सः छत्वमपि विकल्पेन अस्ति इति कृत्वा यत्र छत्वं भवति तत्र इदं तृतीयं रूपं। ततः अग्रिमं सूत्रं वर्तते झरोझरि सवर्णे। केन किं? तत्र चकारस्य लोपः क्रियते। झर्वर्णस्य झरिवर्णे परे सति लोपः क्रियते। सवर्णे झर् परे सति चेत् चकारस्य लोपः अन्तिमं रूपम् एकं भवति सै छम्भुः इति। इमानि चत्वारि रूपाणि सर्वत्र उपलभ्यन्ते। तत् कथं स्मर्तव्यं? तस्य कृते एकं सिद्धान्तकौमुदौ इयं कारिका पठ्यते। तत्रापि किञ्चित् परिवर्तनम् आवश्यकम्। ओके, तत्र रूपाणि चत्वारि यानि उक्तानि तस्य विषये एव अत्र स्पष्टतया कथितं। प्रथमं रूपम् अस्ति यछौ नाम किं? तत्र किं किम् अस्ति? श्चुत्वं कृतं, छत्वं कृतं। श्चुत्वं छत्वम् इत्यनेन सै छम्भु इति रूपं लभ्यते। पुनः अत्र श्चुत्वं पुनः तुक् आगमः पुनः छत्वम् इति ज्ञातव्यं। श्चुत्वं नकारस्य स्थाने यकारः कृतः, चकारः तुक् आगमेन आगतः, तथा छकारः छत्वसन्धेन चेत् रूपम् एवं भविष्यति सै छम्भुः इति। यत्र छकारस्य अभावः वर्तते तत्र साक्षात् शकार एव अवशिष्यते। ञकार च वर्गः नाम श्चुत्वं तथा शकारः तथैव अवशिष्यते चेत् सै शम्भुः इति रूपं। तथा अन्ते यत्र केवलं श्चुत्वं भवति तत्र सै
शम्भुः इति रूप चतुष्टयम् अवगतम् एतत् किञ्चित् क्लेशाय स्यात् यदि नावगतं चेत् एकं किमपि रूपं स्मरन्तु तावदेव सर्वं साधु एव भवद्भिः साई शम्भु लिख्यते सयत् शम्भु लिख्यते अथवा साई शम्भु लिख्यते किमपि लिख्यते चेत् साधु एव इति कृत्वा चिन्तनं टेन्शन् मास्तु चिन्तनम् आवश्यकम् अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु एतस्मिन् विषये किमपि सेशन त्याचं अन्यत् ओके वयं पूर्णमदः कुर्मः ततः अन्यत् जायिन् कुर्मः मम ध्वनि न श्रोतुं शक्नोति कोऽपि किमपि पृष्टं वा भवत्या वदतु वदतु ते एक आहे ना चेंशा त्याचं प्रोनाउन्सिएशन कसं करायचं अंत अंत स्लाइड अस्ति ना एतत् खलु हे एतत् शम्भो चेंशा अरे अत्रापि किञ्चित् क्षम्यतां अरे शम्भो चेंशा दर्शयामि एकनिमिषम् अत्रापि किञ्चित् परिष्कारः आवश्यकः हे पुढचं किम् अत्र किम् एतत् एतत् कथं उच्चारणं कर्तुं शक्नोति अस्य कारिकायाः ओके ज्ञाक्षा तत्र एकः शब्दः त्यक्तः मया नाम प्रमादात् जातः अधुना समीचीनम् अष्टाक्षरं पादे भवेयुः क्षम्यताम् आता इदानीं सम्यक् अस्तु ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ एतत् सर्वं टैप् करणीयं भवति इति कृत्वा तत्र कदाचित् प्रमादः भवति क्षन्तव्योऽहं तस्य कृते अस्तु मिलामः पुनः